नमो भगवते वासुदेवाय। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष विघ्नस्वरा तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृतां यदा विनिमयो यत्र त्रिसर्गो मृषा ताम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मप्रोञ्जितकैतगोत्र परमो निर्मत्सराणां सदां वेद्यं वास्तवमत्र वस्तु शिवदं तावत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात्। निगमकल्पतरोर्गलितं बलं सुगमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयम् मुहुरगो रसिका भुवि भावुका नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं तदोदयमुदीरयेत्। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरककादर आजुहाव पुत्रेदि तन्मयदया तरवोऽभिनेदु तं सर्वभूतहृदयं मुनिमानदोऽस्मि। स्वानुभावमखिल श्रुतिसारमेघम् आध्यात्मदीपमतिथितीर्षतां तमोन्तं संसारिणां करुणयागपुराणगुह्यं तं व्याससूनुम् उभयामि गुरुं मुनीनाम्। मूगं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमकं वन्दे परमानन्दमाधवम्। यं ब्रह्मा वरुणेन्द्ररुद्रमरुदस्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततत्कदेन मनसा पश्यन्ति यं सामयोगिनो यस्यान्तं न विदुःसुरासुरगणा देवाय तस्मै नमः। कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारगः वेदवेद्यं परं ब्रह्म भासदां पुरदो मम। भूतेर्महद्भिर्य इमा पुजो विभुक्निर्मायसेदे यदमूषु पूरुषग मुक्ते गुणान् षोडश षोडशात्मक सोलं कृशिष्ट भगवान् भजांसि मे। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तावत्रयविनाशाय श्रीकृष्णाय वयं नुमः। श्रीहरे नमः श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। तृतीयस्कन्धः अथ प्रथमोऽध्यायः श्रीशुक उवाच एवमेतत् पुरा पृष्टो मैत्रेयो भगवान् किल छत्रावनं प्रविष्टेन त्यक्त्वा सुगृहं बुद्धिमत्। यद्वा अयं मन्द्रकृद्वो भगवानखिलेश्वरः पौरवेन्द्रगृहं हित्वा प्रविवेशात्मसात्कृतम्। यजोवाचां पुत्रः शत्रुर्भगवता मैत्रेयेण ससङ्गमः कदा वा सह संवाद एतत् वर्णय न प्रभो। न ह्यल्पार्थोदयस्तस्य विदुरस्यामलात्मनः तस्मिन् वरीयसी प्रश्न साधुवादोपबृंहितः। स एवं ऋषिवर्योऽयं पृष्टो राज्ञा परीक्षिता प्रत्यागतं सुबहुविध प्रीतात्मा श्रूयतामिति। श्रीशुक उवाच यदा तु राजा स्वसुतान् साधून् पुष्णन् धर्मेण विनष्टदृष्टिः भ्रातुर्यविष्टस्य सुतान् विबन्धून् प्रवेशलाक्षा भवने ददाह। यदा सभायां कुरुदेव देव्या केशाभिमर्शं सुतकर्मगर्क्यं न वारयामास नृभस्नुषायाक स्वासेर्हरन्त्या कुजकुङ्कुमानि। द्यूते त्वम् अधर्मेण जितस्य साधो सत्यावलम्बस्य वनागतस्य न याचदोदात् समयेन दायं तमोजुषाणो यदजातशत्रोः। राजपार्थप्रहितः सभायां जगद्गुरुज्ञानि जगाद कृष्णक नतानि पुंस्याम् अमृतायाननानि
अमृतायनानि राजोरुमेने क्षतपुण्यलेशे यदोपहूतो भवनं प्रविष्टो मन्द्राय पृष्टः किल पूर्वजेन अधाह तन्मन्त्रदृशां वरीयान् यन्मन्त्रिणो वैदुरिकं वदन्ति अजातशत्रो प्रतियच्छदायं तिदिक्षतो दुर्विषहं तवागक सखानुजो यत्र वृकोदरापि ससन्दृशाय त्वमलं बिभेषि पार्तां स्तु देवो भगवान् मुकुन्दो गृहीतवान् साक्षिदि देवदेवक आस्ते स्वपुर्यां यदु देवदेवो विनिर्जिदाशेषनुद्रुदेवदेवक स एष दोष पुरुषद्विडास्ते गृहान् प्रविष्टो यम् अपत्यमत्याह पुष्णादि कृष्णादिमुगो गदश्री तृदस्ति त्यजाशैवं कुलकौशलाय इत्युचिवां तत्र सुयोधनेन प्रवृद्धकोपस्फुरिदादरेण असत्कृतः सपृहृणीयशीलः चत्ता सगर्णानुजसौबलेन कयेन मत्रो वजुहावजिन्नं दिप्मं दास्यासुतं यद्बलिनैव पुष्टः तस्मिन् प्रदीप परकृत्यास्ते निर्वास्य तामाशु पुराक्षसानः स इत्थम् अत्युल्बणकर्णबाणैर्भ्रातुः पुरो मर्मसु ताडितोऽपि स्वयं धनुर्द्वारि निधाय मायां गदव्यधो यादुरुमानयानः समर्गद कौरव पुण्यलब्धो गजापया तीर्थपदपदानि अन्वाक्रमत् पुण्यचिकीर्चयोर्व्यां स्वादिष्टदो यानि सहस्रमूर्तिः पुरेषु पुण्या पवनाद्रिकुञ्जे अपङ्गचेतो येषु सरित्सरस्सु अनन्दलिङ्गै समलङ्कृतेषु चचारतीर्थायतनेष्वनन्य काम्बर्यडन्मेदि विविक्तवृत्तिः सदा प्लुतो दशयनो वधूदक अलक्षितः स्वैरवधूतवेषो व्रतानि चेरे हरितोषणानि इत्थं व्रजन् भारतमेव वर्षं कालेन यावत् गतवान् प्रभासं तावच्च शासक्षिरिमेघचक्रम् एकादपत्रामजितेन पार्थः तत्रादशुश्राव सुहृद्विनष्टिं वनं यदा वेणुजवग्निसंशयं संस्पर्धया दत्तमगानुशोचन् सरस्वतीं प्रत्यज्ञाय तूष्णीम् तस्यां त्रिदस्यो शनसो मनोज्ञ पृथोरदागे नेरसितस्य वायोः तीर्थं सुदासस्य गवां गुहस्य यच्छ्राद्धदेवस्य स आशिषेवे पुण्यानि चेहर्ष देवैः कृतानि नानायतनानि विष्णोः प्रत्यङ्गमुख्याङ्कितमन्दिराणि यदर्शनात् कृष्णमनुस्मरन्ति तदत्स्वदीव्रज्य सुरेष्ट्रमृद्धं सौवीरमत्स्यान् कुरुजाङ्गलाश्च कालेन तावदनुम् अमुनामुपेत्य तत्रोद्धवं भागवतं ददर्श सर्वत्र गोविन्द नाम संकीर्तन गोविन्द गोविन्द स वासुदेवानुचरं प्रशान्तं बृहस्पति प्राक्तनयं प्रतीतम् आलिङ्ग्य साढं प्रणयेन भद्रं तानामपृच्छत् भगवत्प्रजौन कच्चित् पुराणौ पुरुषौ स्वनाभ्यपात्मानुवृत्त्येक किलावतीर्णौ आसाद ऊर्व्या कुशलं विधाय कृदक्षणौ कुशलं शूरगेः कच्चित् कुरूणां परमः सुखन्नो भामसास्ते सुमङ्गशौरीं यो वै स्वश्रूणां पितृवद्ददाति वरान् वदानो वरदर्पणेन कच्चित् वरुदादिपदिर्यदूनां प्रत्युप्न आस्ति सुगमङ्गवीरकायं रुक्मिणी भगवतो बिलेभे आराध्य विप्रान् स्मररामादिगर्गे कच्चित् सुखं सातद विष्णुभोज दाशार्हकाणाम् अधिपस् आस्ते यमभ्यषिच्छत् सदपत्रनेत्रो नृपासनाशां परिहृत्य दूरात् कच्चिद्धरे सौम्यत् सुदस्सदृक्ष आस्ते गृणीरधिनां साधु साम्बका असुदयं जाम्बवती व्रताढ्या देवं गुहं योऽम्बिकया धृतोऽग्रे हेमं स कच्चिद्दारास्ते यन्फाल्गुनाल्ब ददनु रहस्यः देवेन्द्र सादोषध सेवयैव
गिदिं तदीयां विधिभिर्दुरापम् कञ्चिद्बुधस्वस्त्यनमीव दास्ते श्वः फल्कपुत्रो भगवत्प्रपन्नः यकृष्णपादाङ्गितमार्गपांसुः अचेष्टद प्रेम विभिन्नधैर्यः कच्चिच्चिवं देवकभोजपुत्र्या विष्णुप्रजाया इव देवमाधुभूजा वै स्वगर्भेण ददार देवं तृतीयदा यज्ञविधानमर्थम् अप्पिस्विदास्ते भगवान् सुगम्भो यस्वात्वदां कामदुःखो निरुद्धः यम् आमनन्ति स्मः शब्दयोनिं मनोमयं सत्त्वतुरीयतत्त्वम् अपस्विदन्नेज निजात्मदैवम् अनन्यवृत्त्या समनुव्रताये हृदीकसत्यात्मचारुदेष्ण गदादयः सुस्थिचरन्ति सौम्य अभिस्वदार्भ्यं विजयाच्युताभ्यां धर्मेण धर्म परिपाति सेतुं दुर्योधनोदप्यदयत्सभायां साम्राज्यलक्ष्म्या विजयानुवृत्त्या किं वा कृदाकेष्वकमत्यमर्षि भीमो हिवद्दीर्घतलं विमुञ्चत् यस्याङ्घ्रिपादं रणपूर्णसेहे मार्गं गदाया चरदो विचित्रम् कच्चिद् यशोदारदरूतपानां गाण्डीवदन्वो द्वन्द्वो अपरातातिरास्ते अलक्षितो यच्चर कूडगूढो मायागिरादो गिरिशस्तु दोष यमौवत्स्वित्तनयौ प्रदाया पार्थैर्वृदौ पक्ष्मभिरक्षणैव रेमाद उत्थाय मृदेश्वरिक्तं परासुपर्णा वज्रवक्त्रात् अहो पृथापि ध्रुयतेर्बकार्थे राजर्षिवर्येण विनाभितेन यस्त्वेकवीरो धिरथो विजिज्ञे धनुर्द्वितीयः कगुभश्च सहस्रः सौम्यानुशोचे तमतपदन्तं प्रादे पदेदाय विदुद्रुहेय निर्यापितो येन सुपुत्सपुर्य अगस्वपुत्रान् समनुव्रतेन सोऽहं हरेर्मर्त्य विडम्बनेन दृश्यो नृणां चालयदो विधातुः नान्योपलक्ष्य पदवीं प्रसादात् चरामि पश्यन् गदविस्मयोऽत्र नूनं नृपाणां तदोत्पदानां मगे मुकुश्चालयतां मुक्तमुभिः पदात् प्रपन्नार्थिजिहृश्च योषोऽपि उभैक्षता कं भगवान् कुरूणाम् अजस्य जन्मोत्पदनाशनाय कर्माण्यकर्तुर्ग्रहणाय पुंसां नन्वन्यदा कोर्हति देहयोगं परो गुणानामुदकर्मतन्त्रम् तस्य प्रपन्ना किल लोकपानाम् अवस्थितानाम् अनुशासने से अर्थाय जातस्य दुष्वजस्य वार्तां सखे कीर्तय तीर्थकीर्तेः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे विदुरोद्धव संवादे प्रथमोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।